आपो ह यद्रुहतीर्गर्भमायन् आपो ह यद्रुहतीर्गर्भमायन् आपो ह यद्रुहतीर्गर्भमायन् आपो ह यद्रुहतीर्गर्भमायन् आपो ह यद्रुहतीर्गर्भमायन्। दक्षं दधाना जनयन्ती स्वयंभुं दक्षं दधाना जनयन्ती स्वयंभुं दक्षं दधाना जनयन्ती स्वयंभुं दक्षं दधाना जनयन्ती स्वयंभुं दक्षं दधाना जनयन्ती स्वयंभुं। तत इमेऽध्यसृज्यन्त सर्गाः तत इमेऽध्यसृज्यन्त सर्गाः तत इमेऽध्यसृज्यन्त सर्गाः तत इमेऽध्यसृज्यन्त सर्गाः तत इमेऽध्यसृज्यन्त सर्गाः। अध्यो वा इदं समभूतु अध्यो वा इदं समभूतु अध्यो वा इदं समभूतु अध्यो वा इदं समभूतु अध्यो वा इदं समभूतु। तस्मादिदं सर्वं ब्रह्म स्वयंभुविति तस्मादिदं सर्वं ब्रह्म स्वयंभुविति तस्मादिदं सर्वं ब्रह्म स्वयंभुविति तस्मादिदं सर्वं ब्रह्म स्वयंभुविति तस्मादिदं सर्वं ब्रह्म स्वयंभुविति। तस्मादिदं सर्वं शिथिलमिवाध्रुवमिवा भवतु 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 तस्मादिदं सर्वं शिथिलमिवाध्रुवमिवा भवतु। प्रजापतिर्वावततु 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 प्रजापतिर्वावततु। आत्मनात्मानं विधाय आत्मनात्मानं विधाय आत्मनात्मानं विधाय आत्मनात्मानं विधाय आत्मनात्मानं विधाय। तदेवानुप्राविशतु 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 तदेवानुप्राविशतु। तदेशाभ्यनुक्ता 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 तदेशाभ्यनुक्ता।